ततो युद्ध परिश्रान्तम् समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यम् सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षय्यं परमं शुभम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् रश्मिमन्तं समुद्यन्तम् देवासुरनमस्कृतम् पूजयस्व विवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवात्मकोह्येषः तेजस्वीरश्मिभावनः एष देवासुरगणान् लोकान् पातिगभस्थिभिः एष ब्रह्मा च विष्णुश्च शिवस्कन्धः प्रजापतिः महेन्द्रोधनदः कालः यमः सोमोह्यपां पतिः पितरो वसवः साध्याश्विनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणः ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः हरिरश्वः सहस्राक्षिः इमान् इमिरोन्मथनः शुम्भुः त्वष्टामार्ताण्ड अंशुवान् हिरण्यगर्भः शिशिरः कपनो भास्करो रविः अग्निगर्भोदितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथस्तमो भेदि ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रः विन्ध्यवीथी प्लवङ्गमः आरवीमण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्व महातेजः रक्तः सर्वभवोद्भवः